इदं सुरूपं तथा वा कलत्रं यशश्चारुचित्र धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् अणुर्बृहत् कृशस्थूलो गुणभृन्निर्गुणो महान् अधृतस्वधृतस्वास्य प्राग्वंशो वंशवर्धनः। तत्र अणुः इति शब्दः अत्यन्तं सूक्ष्मः सूक्ष्मस्वरूपः इत्यर्थे अयं शब्दः प्रयुक्तो वर्तते। एषोऽणुरात्मा चेतसा वेदितव्यः इति मुण्डकोपनिषद्वाक्यं वर्तते। तदनुसारेण अयं शब्दः प्रयुक्तः। अणशब्दे इति धातोः उप्रत्ययः तेन अणुशब्दो भवति। अर्थस्तु पूर्वोक्त एव। अणवे नमः। बृहत् इति बृहत् इत्युक्ते ब्रह्मशब्दस्य योऽर्थः स एव अत्र अर्थः ग्रहीतुं शक्यते। ब्रह्म इत्यस्यापि बृहत् इत्यर्थः। बृहिवृद्धौ इति धातुः। बृहत्वात् ब्रह्मणत्वाच्च ब्रह्म इत्येव उच्यते। तथा च अर्थः समानः। बृहते नमः। कृशः इति तत्र अस्थूलमननु अह्रस्वमदीर्घम् इत्यादि श्रुत्या स्थौल्यं निषिध्यते। अननु इत्यत्र अणुपरिमाणवत्वमपि निषिध्यते। उपनिषत्सु प्रायेण उभयमपि निषिध्यते। अणोरणीयान् महतो महीयान् इति परस्परविरुद्धमिव प्रतीयमानं वचनमपि तत्र भवति। तत्र भगवत्स्वरूपे यत्किञ्चित् परिमाणादिकम् अस्माभिः प्रकल्प्यते तत्सर्वं कञ्चन उपाधिमादाय इव प्रकल्प्यते इति सूचयितुम् एतादृशं वचनं भवति। तदनुसृत्य एतादृश स्तोत्रेष्वपि तथाविधं वचनं क्रियते। अणुः बृहत् इति परस्परविरुद्धार्थकमिव नामद्वयम्। कृशः स्थूलः इति तद्वदेव परस्परविरुद्धार्थकमिव प्रतीयमानं नामद्वयम्। उभयमपि अर्थविवक्षाविशेषमादाय अस्माभिः योजयितुं शक्यते। कृशवस्तुस्वरूपः इति कृत्वा कृशः इति। कृशशब्दस्य स्वल्पः इत्यर्थः। कृशतनूकरणे इति धातुः। ततः कर्तरि कृतप्रत्ययः कृशः इति। कृशाय नमः। स्थूलवस्तुस्वरूपः यत्किञ्चित् स्थूलं जगद्दृश्यते तत्सर्वं भगवत्स्वरूपादभिन्नं परमार्थतः भिन्नं नास्ति इत्यभिप्रायेण जगत्स्वरूपं भगवति सूक्ष्म तादात्म्येन आरोप्य वा स्थूलः इति कीर्त्यते इति वक्तुं शक्यते। स्थूलाय नमः। गुणभृत् उपासनार्थं कल्पितगुणाः अनेके भगवतः वर्तन्ते इति कृत्वा गुणान् बिभर्ति इति गुणभृत्। भृञ्धातोः क्विप्रत्ययः तदानीं गुणभृत् इति शब्दो भवति। अनेकगुणवान् अनेककल्याणगुणवान् अनन्तकल्याणगुणवान् इति उपासनार्थं कल्पिताः गुणाः तान् अभिप्रेत्य इदं नाम प्रवर्तनीयं। गुणभृते नमः। निर्गुणः इति अग्रिमं नाम। इदञ्च परमार्थतः भगवतः न कोऽपि गुणः वर्तते। सर्वेपि इमे गुणाः उपासनार्थम् आरोपिताः कल्पिताः भवन्ति इति कृत्वा परमार्थतः गुणशून्यः इति निर्गुणं ब्रह्मतत्त्वम् अभिप्रेत्य निर्गुणः इति। साक्षी चेता केवलो निर्गुणश्च इति श्रुतिः। निर्गुणाय नमः। तदनन्तरं महान् इति। केवलेन तर्केण वक्तुं न शक्यते इति। तर्कितोपि वक्तुं न शक्यते इति कृत्वा महान् इति। अशब्दः अस्पर्शः महान् इत्यादि शब्दाः तत्र वर्तन्ते। महत्त्वयुक्तत्वाद् वा महान् इति वक्तुं शक्यते। महधातोः अत्तु प्रत्ययः दीर्घश्च कर्तव्यः। महते नमः। गुणभृन्निर्गुणो महान् अधृतस्वधृतस्वास्यः इत्यादि अग्रिमः पादः। अधृतः इत्युक्ते न केनापि ध्रियते इत्यधृतः। सर्वान् अयं धारयति सर्वधारकत्वात्। सर्वस्य पदार्थस्य धर्ता अयं भवति। अयं तु भगवान् केनापि अन्येन न ध्रियते इति कृत्वा अधृतः इत्युच्यते। धृञधातोः कतप्रत्ययं कृत्वा धृतशब्दं निष्पाद्य अनन्तरं न धृतः अधृतः इति नञ् तत्पुरुषसमासः कर्तव्यः। अधृताय नमः। त्वधृतः इति एतदनन्तरं
स्वेनैव धृतः स्वधृतः इत्यर्थः। स्वधृतः स्वेनैव धृतः न अन्येन इति। त्वे महिम्नि प्रतिष्ठितः इत्यादि श्रुतिः तत्र प्रमाणं। भगवतः कश्चित् आधारो अन्यः नास्ति इत्येव तात्पर्यम्। स्वधृताय नमः। अधृतस्वधृतस्वास्यः इति अग्रे। स्वास्यः शोभनम् आस्यम् अस्य इति स्वास्यः। तु आस्यं तु इत्यस्य शोभनम् इत्यर्थः। शोभनम् आस्यम् अस्य वदनम् अस्य वर्तते इति स्वास्यः इति शब्दः। असुक्षेपणे इति धातोः ण्यत् प्रत्ययः आस्यम् इति भवति। सु इति योजनीयं स्वास्यः इति लभ्यते। स्वास्याय नमः। तदनन्तरं प्राग्वंशः इति। प्राक् सूर्यादीनां वंशिनां वंशात् पूर्वस्मिन् काले उद्भूतः प्राग्वंशः। सूर्यादयः ये वंशप्रवर्तकाः भवन्ति, सूर्यवंशः चन्द्रवंशः इत्येवं, ते वंशिनः, तेषां वंशात् पूर्वस्मिन् काले वंशः स्वस्मादुद्भूतः प्रपञ्चः अस्य वर्तते इति प्राग्वंशः इत्येवम् अस्य शब्दस्य व्याख्यानं कृतं दृश्यते। प्राग्वंशाय नमः। वम उद्गिरणे इति धातोः शक् प्रत्यये वंशः इति शब्दो भवति। वंशवर्धनः इति अन्तिमं नाम। वंशशब्दं निष्पाद्य अनन्तरं वंशं वर्धयते, वंशं वर्धयति इति वंशवर्धनः। वर्धयति इत्यस्य पोषयति इति वा नाशयति इति वा अर्थद्वयं सम्भवति। द्वेधा अपि भगवती अभिप्रायभेदेन योजयितुं शक्यते। जगतः पोषकः जगतः संहर्ता इति एतद्वयं कृत्यद्वयमपि भगवतो वर्तते इति कृत्वा वंशवर्धनः इति भगवान् स्तूयते।